बृहस्पतिर्दधातु ओम शांति शांति शांति। नमो ब्रह्मणे नमो अस्मत्तये नमः पृथिव्यै नमः औषधीभ्यः नमो वाचे नमो वाचस्पतये नमो विष्णवे महते करोमि। ओम शांति शांति शांति। नमो वाचे जातो दिशा जाता दिशा तस्यै वाचे नमो नमो वाचे नमो वाचस्पतये नमः ऋषिभ्यो मन्त्रकृभ्यो मंत्रपतिभ्यो महामानुषयो मंत्रकृता मंत्रपतयः परा दुर्माहृषि मंत्रकृतो मंत्रपति परादां वैश्वदेवीं वाचमुद्यासकं शिवामदस्ताञ्जुष्टां देवेभ्यः शर्मवेभ्यो शर्मपृथिवी धर्मचन्द्रश्च सूर्यश्च शर्म ब्रह्म प्रजापति भूतं वदिष्ये भुवनं वदिष्ये तेजो वदिष्ये यशो वदिष्ये तपो वदिष्ये ब्रह्म वदिष्ये सत्यं वदिष्ये अहमिदमुपस्तरणमुपस्तृणमुपस्तरणं मे प्रजायै पशूनां भूजादुपस्तरणमहं प्रजायै पशूनां भूजासं प्राणापानो मृत्योर्मापादं प्राणापानो मामाहादिष्टं मधुमदिष्ये मधुजनिष्ये मधुभक्ष्यामि मधुवदिष्यामि मधुमदीन् देवेभ्यो वाचमुद्यासकं शुश्रूषेण्याः मनुष्येभ्यस्तं मा देवा अवन्तु शोभायै वदन्तु। ओम शांति शांति शांति। ओम शन्नो वातः पवतां मातरिष्वा जन्नस्तपतु सूर्यः महारजं भवन्तरश्वगोरात्रिः प्रतिधीरतां समुदानो न्यच्छतुषमादित्यौदेतुनः शिवारश्चन्दमा भवसुररेखाधरस्वती मादेव्यो वसन्तृषि विडाहि भास्करिवास्तु मद्वास्तु मन्तो भूयास्मत् भावास्तो ओश्चिस्वक्यभास्तु स भूयाद्यो अस्वान्वेत्सि प्रतिष्ठासि प्रतिष्ठावन्तो भूयास्मः प्रतिष्ठाया आश्चिस्वक्य प्रतिष्ठः स भूयाद्यो अस्वान्वेत्सि अवातवाहि भेषजं विवातवाहि यद्रपः भगो हि विश्वभेषजो देवानां दूतकीयसे आग्मौ वातौ वातः सिंहोरापरापरः आवादुपरान्यो वादुयद्रपः यदतो वातते गृहे वृतस्य निधनहितः ततो नो देहि जीवसे ततो नो देहि भेषजं ततो नो मह आपः वात आवातु भेषजं शम्भोर्मजो भूर्णो हृदये प्रणआयोगोषितारिषतु इन्द्रस्य गृहोसितं वा प्रपद्ये स दुःश्राश्वः सह जन्मे अस्तु तेन भूः प्रपद्ये भुवः प्रपद्ये सुवः प्रपद्ये भूर्भुवः सुवः प्रपद्ये वायुं प्रपद्ये नार्तान् देवतां प्रपद्ये स्मानमाखिलं प्रपद्ये प्रजापतेर्ब्रह्मकोशं ब्रह्म प्रपद्य ओं प्रपद्ये अन्तरिक्षं मौर्वन्तरं बृहदग्ने प्रभराश्चर्यावातः स्वस्त्या स्वस्तिमान्तया स्वस्त्या स्वस्तिमानसानि प्राणापानो मृत्योर्मापादं प्राणापानो मामाहादिष्टं मयि मेधां मयि प्रजां मयि यज्ञस्तेजो दधातु मयि मेधां मयि प्रजां मयि इन्द्रियं दधातु मयि मेधां मयि प्रजां मयि सूर्यो राजो दधातु दिभिरक्तभिः परिपालमस्माननिष्ठेभिरश्विना सौभगेभिः तन्नो मित्रो वरुणो मामहन्तावदिति सिन्धः पृथिवीमुदद्यौः कयानश्चित्र आभुवधूती सदा वृधः सखा कया सतिष्ठजावृता कस्वा सत्योमदानां मगोहिष्ठो मत्सहन्नः दृढातिदारुदेवसु अभीषमस्सखीनामविताजरितॄढां शतम्भवास्युतिभिः वयस्सु परिणापसेतुरिन्द्रं प्रियमेधार्षजो नाथमानाः अपदभान्तपूर्णिः पूर्धिचक्षुर्मुमुध्यस्तान् निधयेव बद्धान् शन्नो देवीरभिष्टय आपो भवन्तु पीतये श्रियोरभिस्रवन्धुनः ईशानावार्याणां क्षयन्तीश्चर्षणीनाम् अपोयासामि भेषजं सुमित्रा न आपौषधयः सन्तु दुर्मित्रास्तस्मै भूयासुभ्योऽस्मान् च वयं विश्वः आपोहिष्ठामयो भवत्तान ऊर्जे दधातनः अहेरणाय चक्षसे योगशिवतमोरभस्तस्य भागे देहनः शिवतीरिवमातरः तस्मा अरङ्गवापभोजस्य क्षयाय हिंवथ आपोजनयधातनः पृथिवी शान्ता भाग्निना शान्ता धामे शान्ता विषगोषमयद् मयितरिष्वगो शान्तं तद्वायुना शान्तं तन्मे शान्तगोषतगोषमयद् यो शान्ता सादित्येन शान्ता धामे शान्ता पृथिवी शान्तिरन्तरिक्षगो शान्तिर्द्यौ शान्तिर्दिशः शान्तिरवान्तरदिशा शान्तिर्वायुश्शान्तिरादित्यः शान्तिश्चन्द्रमः शान्तिर्नक्षत्राणि गिरावः शान्तिरोषधयः शान्तिर्वनस्पतयः शान्तिर्गौः शान्तिरगाशान्तिरक्षशान्तिः पुरुषशान्तिर्ब्रह्मशान्तिर्ब्राह्मणशान्तिः शान्तिरेव शान्तिः शान्तिर्मे अस्तु शान्तिः
सर्वशान्त्या मह्यन्ति पदे चतुष्पदे च शान्तिं करोमि शान्तिर्मे अस्तु शान्तिः एह श्रीश्च श्रीश्च धृतिश्च नमो मेधा प्रतिष्ठा श्रद्धा सत्यं धर्मश्चैतानि मोत्तिष्ठन्तमनुत्तिष्ठन्तु मामकुश्रीश्च धृतिश्च नमो मेधा प्रतिष्ठा श्रद्धा सत्यं धर्मश्चैतानि मामाहादिषुः दारिषा स्वायुषो दोषधीनाकुम्रसेनोत्पर्जन्यस्य दुष्पेणोदस्तामृताकुं खलु तच्चक्षुर्देवहितं पुरस्तात् शुक्रमुत्सरद् पश्येम शरदशतं जीवेम शरदशतं नन्दाम शरदशतं मोदाम शरदशतं शृणवाम शरदशतं प्रप्रवाम शरदशतमजीतास्याम शरदशतं जोक्षसूर्यदृशे युदगान् महतोर्णवाभिभ्राजमानः शरीरस्य मध्यात् समादृशभोलोहिताक्षः सूर्यो विभक्तिन्मनसा पुनातु ब्रह्मणश्चोतन्यसि ब्रह्मण आनेस्थो ब्रह्मण आवपनमसि धाविधेनं पृथिवी ब्रह्मणामहि महदन्तरिक्षं दिवं दाधारं शिवीकुं सदेवाञ्जदहं ते वेदकदहं धारयामि मामद्वेदो दिविस्रसतु वेदामनीषे मावितागुणसमीची भूतस्य भव्यस्यावरुद्धि सर्वमायुरजामि सर्वमायुरजामि आभिर्गीर्भिर्यवतो न पूर्णमाप्याय हरिभो वर्धमानः भूयिष्ठभाजोऽधे स्याम ब्रह्म प्रामाविश्वतं नो माहासीद शान्ति शान्ति शान्तिः प्रदामायुद्धनञ्च ॐ शान्ति शान्ति शान्तिः तच्छंयोधीमहे गादैयज्ञपदये देवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिघातु भेषजं तन्नो अस्तु द्विपदे चतुष्पदे ॐ शान्ति शान्ति शान्तिः तन्नो मित्रश्रं वरुणः तन्नो भवत्परिषभः तन्नो इन्द्रो बृहस्पतिः तन्नो विष्णुर्विक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्ति शान्ति शान्तिः सहनावतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु महाविद्विषावहै ॐ शान्ति शान्ति शान्तिः सहनावतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु महाविद्विषावहै ॐ शान्ति शान्ति शान्तिः सहनावतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु महाविद्विषावहै ॐ शान्ति शान्ति शान्तिः भूमिर्भोम्नाद्यौर्वरिणान्तरिक्षं महित्वा उपस्थेते देव्यदिदेग्यवन्नादमन्नाद्याजातधे आयङ्गौ सृष्टिरक्रमे दशरन्मातरं पुनः वितरं च प्रयन् सुवः विपुंशद्धामविराजति वाक्पतङ्गाय शिश्रिये प्रत्यस्य वहद्युभिः अस्य प्राणादपानत्यन्तश्चरतिरोदनः व्यक्षन्महिषस्वः यद्वा क्रुद्धः परोपभञ्जनायतवत्या सुकल्पमग्ने तत्त्वगुणस्तोऽस्ति प्रजापति यत्ते मन्युपरोक्तस्य पृथिवीमनुदध्वसे आदित्या विश्वे रक्षेवावसवश्वसमाभरन् वैदिनी देवी वसुन्धरा स्यात् वसुधा देवी वासुकी ब्रह्मवर्चसः पितॄणां श्रोत्रं चक्षुर्मनः देवी हिरण्यगर्भिणी देवी प्रसूपरी सदने सत्याजने सीधा पुत्रवती सावित्री आनो देवी मह्यङ्गी शृङ्गे शृङ्गे यज्ञे यज्ञे विभीषणी इन्द्रपत्नी व्यापिनी सरसिजतिः आजुमती जलशयनी स्वयन्धा राजा सत्यम्भो परिमेदिनी गोपरिधत्सङ्गाय विष्णुपत्नीं महीं देवीं माधवप्रियां लक्ष्मीं प्रियसखीं देवीं मान्यस्युतवल्लभां धनुर्धराय विद्महे सर्वसिद्धिं च धीमहि तन्नो धरा प्रचोदयात् श्रोणामृतस्य गोपां पुण्यावस्या पूर्णोमि वाकं महीं देवीं विष्णुपत्नीमधूर्यां प्रतीचीमेनागो हविषा यजामः प्रेधा विष्णुरुगालो विचक्रमे महीं दिवं पृथिवीमन्तरिक्षं
तश्रोणैरिश्रव इच्छमानः पुण्यद्दुष्लोकैर्यजमानाय संहति वृक्षरानिवेशनी यच्छानः शर्म सप्रथाः अदितिर्देवागन्धर्वामनुष्याः पितरो सुरास्तेषां सर्वभूतानां मेदिनी महता मही सावित्री गायत्री जगत्यशुभे पृथ्वी बहुला विश्वाभूता कटमाकाया साहके देवतिष्ठः इक्षुषा यवसस्य फलाढ्ये परिणातपरुशोभितमूले स्वर्णरत्नमणिमण्डपमध्ये चिन्तयेत् सकललोकधेत्रीम् श्यामां विचित्रां नवरत्नभूषितां चतुर्भुजां दुर्गवयोधरां विधाम् गिरीवराक्षीं नवजालिमञ्जरीं सुकन्दधानां शरणं भजामहे तत्त्वमिवतिथ पुनापुनन्तो यत्र धीरा मनसा पातं कथा अत्रा कथा यस्तथ्यानि जानते भद्रीशां लग्नेर्निहिताधिदासी प्रणो देवी सरस्वती वाजेभिर्वादिनीवती धीनामवित्र्यवतु गौरीमिमाय सलिलानि तक्षत्येकपदी द्विपदी सा चतुष्पदी अष्टापदी नवपदी बभूपदी सहस्राक्षर परमेभ्यो मन् ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देशङ्गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनाथप्रबोधिनीं श्रियं देवीं उपक्वये श्रीर्मा देवी तुषदां तां सोऽस्मितां हिरण्यप्राकारामहार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपक्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवदुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये अलक्ष्मीर्वेणस्य तां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानुतपदानुदन्तमायान्तरायाश्च उपैतुमान् देवदखः कीर्तिश्च मणिनादः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे शुक्तिपातामलान्येष्ठावलक्ष्मीर्नाजयाम्यहम् अभूतिमतवृद्धिं च सर्वान् निर्णद मे गृहात् गन्धद्वारान्दुराधनिषान् नित्यपुष्टान्तरीषिणीम् ईश्वरीगुं सर्वभूतानां तामिहोपक्वये श्रियं श्रीर्मे भजतु अलक्ष्मीर्मे नश्यतु मनदः काममाकूतिं वातः सत्यमशीमहि पशूनाकं रूपमन्नस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपश्रयन्तु स्निग्धानि जिक्लीतवसमे गृहे निजदेवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः वाज्रां यः करिणीं यष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽश्वान् विन्देयं पुरुषानहं महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् ॐ पावकानः सरस्वती वाजेभिर्वाचिनीवती यज्ञं वष्टधियावतुः चोदयित्री सुमृतानां चेतं ते सुमदीनां यज्ञं दाधे सरस्वती महो अर्णः सरस्वती प्रचेतयत् केतुना धियो विश्वाविरा आदिति अम्बीतमे नदी ईतमे देवीतमे सरस्वती अप्रशस्ता ईवस्वसि प्रशस्तिमं वनस्पृधि आनो दिवो बृहतः पर्वतादा सरस्वती यजतागन्तु यज्ञं हवन् देवी जुषाना ऋषाची षड्मान्नो वाचमुषती शृणोतु वाग्देव्यै च विद्महे सर्वसिद्ध्यै च धीमहि तन्नो वाणी प्रचोदयात् ॐ ऐं ग्लौं ऐं ॐ नमो भगवति वार्तालि वार्तालि वाराहि वाराहि वराहंधि वराहंधि ऐं ग्लौं ऐं अन्धे अन्धिनि नमः रुन्धे रुन्धिनि नमः जम्भे जम्भिनि नमः मोहे मोहिनि नमः स्तम्भे स्तम्भिनि नमः ऐं ग्लौं ऐं सर्वदुष्टप्रदुष्टानां सर्वेषां
सर्ववाक्चित्तचक्षुर्मुखगतजिह्वास्तम्भनं गुरु गुरु शीघ्रं वश्यं गुरु गुरु ऐं ग्लौं ऐं ठः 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 ऐं हुं फट् स्वाहा वराहमुख्यै विद्महे दण्डनाथायै धीमहि तन्नो हरिः प्रचोदयात् वाराह्यम्बायै नमः उपैतुमान् देवतः कीर्तिश्रवणिनाथः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे वाराह्यम्बायै नमः शुद्धोदकस्नानं समर्पयामि स्नानानन्तरं शुद्ध आचमनीयं समर्पयामि स्नानानन्तरं शुद्ध आचमनीयं समर्पयामि ॐ क्षुद्विपासामलान्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वान् निर्नुतमे गृहात् वाराह्यम्बायै नमः वस्त्रं समर्पयामि ॐ गन्धद्वारान्तुराधरिषान् नित्यपुष्टाङ्करीषिणीं ईश्वरीकुं सर्वभूतानां तामिहोपक्वये श्रियं वाराह्यम्बायै नमः उपवीतं समर्पयामि वस्त्र उपवीतधारणानन्तरं शुद्ध आचमनीयं समर्पयामि ॐ गन्धद्वारा श्रीकीर्मे भजतु अलक्ष्मीर्मे नश्यतु वाराह्यम्बायै नमः सर्व आभरणानि समर्पयामि मनसः काममाकूतिं वाचः सत्यमशीमहि पशूनागं रूपमन्यस्य मयि श्रीश्रयदायतः वाराह्यम्बायै नमः दिव्यश्रीगन्धनं समर्पयामि ॐ कर्दमेन प्रजाभूताभि सम्भवकर्तव प्रियं वासज मे कुले मातरं पद्ममालिनी वाराह्यम्बायै नमः हरिद्रञ्चमयानीतं देवी कल्याणदायिनी सौभाग्यवर्धनं दिव्यं ददामि हरवल्लभे कुङ्कुमं शोभनं दिव्यं सर्वरामङ्गलप्रदं यानीतं महादेवी तुभ्यं दास्यामि सुन्दरि कुङ्कुमलेपनं समर्पयामि ॐ गौर्यै नमः ॐ पद्मायै नमः ॐ शच्यै नमः ॐ मेधायै नमः ॐ देवसेनायै नमः ॐ स्वधायै नमः ॐ स्वाहायै नमः ॐ मातृभ्यो नमः ॐ लोकमातृभ्यो नमः ॐ धृत्यै नमः ॐ तुष्ट्यै नमः ॐ पुष्ट्यै नमः ॐ आत्मनः कुलदेवतायै नमः ॐ ब्राह्म्यै नमः ॐ माहेश्वर्यै नमः ॐ कौमार्यै नमः ॐ वैष्णव्यै नमः ॐ वाराह्यै नमः ॐ इन्द्राण्यै नमः ॐ चामुण्डायै नमः श्रीसाङ्गसपरिवार वाराह्यम्बायै नमः नानाविध परिमलपत्रपुष्प अक्षतान् समर्पयामि ॐ आपस्रजन्तु स्निग्धानि चिक्लीतमसमे गृहे युजदेवीं मातरं श्रियं वा सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः वाराह्यम्बायै नमः साक्षात् दीपं दर्शयामि धूपदीपानन्तरं शुद्ध आचमनीयं समर्पयामि ॐ आर्द्रां यः करिणीं यष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः वाराह्यम्बायै नमः ॐ ताम् आपः जातवेदो लक्ष्मीमनवगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योश्वां विन्देयं पुरुषानहं वाराह्यम्बायै नमः ताम्बूलं समर्पयामि ताम्बूलदर्पणानन्तरं शुद्ध आचमनीयं समर्पयामि नीराजनं दर्शयेत् जगदम्ब विश्वपालिनी माता की जय। ओम
जातवेदसे सुरवाम सोममराते यतो निदहाति वेदः स नः परुषदति दुर्गाणि विश्वानावेव सिन्धुन्दरितात्यग्निः ओं वराहमुखे विद्महे दण्डनाथाय धीमहि तन्नो हरिः प्रचोदयात् दिव्यसुवर्णमन्त्रपुष्पाञ्जलिं समर्पयामि आत्मप्रदक्षिणनमस्कारान् समर्पयामि यस्याः स्मृत्याचनामोक्त्यारभः पूजाक्रियादिषु गुणं सम्पूर्णदाय्यानि सत्योमन्दे नमच्छिदं मन्त्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वरी यत्पूजितं मया देवी परिपूर्णं तदस्ते पूजया शरण्नवरात्रोत्सवाख्ये कर्मणि द्वितीयदिवस प्रातःकालसमये यदायक्ति श्रीसूक्तपूजाविधानेन षोडशोपचारपूजया भगवती सर्वात्मिका वाराही देवता सुप्रीता सुप्रसन्ना वरदा भवतु एतत्फलं श्रीपरमेश्वरार्पणमस्तु। जगदम्ब विश्वपालिनी माता की जय। कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीरसादनं प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामवित्र्यवतु। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ प्रातरग्निं प्रातरिन्द्रगं हवामहे प्रातर्मित्रावरुणः प्रातरश्विनः प्रातर्भगं पूषणं ब्रह्मणस्पतिं प्रातः सोम उत रुद्रगुं हुवेम प्रातर्जिदं भगमुग्रगुं हुवेम वयं पुत्रमतिदेर्यो विधत्ता आध्रश्चिद्यं मन्यमानस्तुरश्चिद्राजादिद्यं भगं भक्षीत्याह भगप्रणेतर्भगसत्यराधो भगेमान्धियमुत वददन्नः भगप्रणोदनयगोभिरश्वैर्भगप्रणुभिरनुबन्तस्याम उदेदानीं भगवन्तस्यामोदप्रपित्व उत मध्ये अह्नाम् उदोदितामघवन् सूर्यस्य वयं देवानागं सुमतौ स्याम भग एव भगवागुम् अस्तु देवास्तेन वयं भगवन्तः स्याम तन्वा भगदर्भ इज्जो हवीमिसनो भगपुर एता भवेह समध्वरायोषसो नमन्तदधिक्रावे वशुतये पदाय अर्वाचीनं वसुविदं भगन्नोरथमिवाश्वा वाजन आवहन्तु अश्वावतीर्गोमतीरण उषासो वीरवतीः सदमुच्छन्तु भद्राः सर्वभाना विश्वतः प्रवेशा स्वस्तिभिः सदा नः व्योमा आग्ने भागिनगुं सन्तमथा भागं चिकीर्षति अभागमग्नेदं कुरु मामग्ने भागिनं कुरु स्वाहा। भाग्यदेवतायै नमः। ॐ देवीं वाचमदरेर्देवास्तां विश्वरूपाः पशवो वदन्ति सा नो मन्त्रे समूर्जन्दुहानाधेनुर्वागस्मानुपसुष्टुसैतु अयं मुहूर्तस्मुहूर्तोऽस्तु यशिवो नाम रूपाभ्यां या देवी सर्वमङ्गला तयोः संस्मरणात् पुंसां सर्वतो जयमङ्गलम्। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपते तेन्द्रियं स्मरामि यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतध्रुवाणि तिरुपतिर्मम कृते सकलकल्याणभाजनं यत्र जायते पुरुषस्तवदं नित्यं प्रजामि शरणं हरिं सर्वदा सर्वकार्येषु नास्ति तेषां मङ्गलम् येषां हृदिस्थो भगवान् मङ्गलायतनं हरिः लाभस्तेषान्ययस्तेषां कुतस्तेषां पराभवः येषामिन्दीवरश्यामो हृदयस्थो जनार्दनः आपदामहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणी नमोऽस्तु ते। श्रीलक्ष्मीनारायणाभ्यां नमः उमामहेश्वराभ्यां नमः कालीहिरण्यगर्भाभ्यां नमः पुरन्दराभ्यां नमः अरुन्धतीवसिष्ठाभ्यां नमः श्रीसीतारामाभ्यां नमः इष्टदेवताभ्यो नमः कुलदेवताभ्यो नमः रामदेवताभ्यो नमः स्थानदेवताभ्यो नमः अस्मत्कर्माङ्गप्रधानदेवताभ्यो नमः मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव। अतिथिदेवो भव अपवित्रः पवित्रो वा सर्वावस्थाङ्गतोऽपि वा यस्परेत् पुण्डरीकाक्षं सबाह्याभ्यन्तरशुचिः।
उवाच समस्तदुर्भिक्षे द्वारा श्रीपरमेश्वरमुद्दिश्य श्रीपरमेश्वरप्रीत्यर्थं शुभे शोभने मुहूर्ते श्रीमहाविष्णोराज्ञया प्रवर्तमानस्याद्य ब्रह्मणः द्वितीयपरार्धे श्वेतपराहकल्पे वैवस्वतं मन्त्रे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखण्डे वेदोदक्षिणदिग्भागे श्रीशैलस्य वायव्यप्रदेशे कृष्णगोदावरयोर्मध्यदेशे समस्तदेवता ब्राह्मण हरिहर गुरुचरणसन्निधौ अस्मिन् वाराहीदेव्याः सन्निधौ समस्तदेवता ब्राह्मण हरिहर गुरुचरणसन्निधौ अस्मिन् वर्तमानव्यावहारिकतान्द्रमानेन स्वस्ति श्री क्रोधिनाम संवत्सरे दक्षिणायने शरदृतौ आश्वीजमासे शुक्लपक्षे द्वितीयायां भृगुवासरे चित्तानक्षत्रे वैधृतिनामयोगे शुभकर्ण एवं गणविशेषणविशिष्टायां शुभतिथौ श्रीपरमेश्वरमुद्दिश्य श्रीपरमेश्वरप्रीत्यर्थं नानागोत्राणां नानानामधेयानां सर्वेषां भक्तजनानाम् आयुष्याभिवृद्ध्यर्थं धर्मग्लान्यधर्माभ्युत्थाननिवृत्तिपूर्वकधर्मसंस्थापनद्वारा प्राणसद्भावविश्वकल्याणसिद्ध्यर्थं श्रीसाङ्गसुप्रभारवाराहीदेव्याः प्रीत्यर्थं शरन्नवरात्रोत्सवाख्ये कर्मणि द्वितीयदिवसः प्रातःकालसमये सम्भवद्भिः द्रव्यैः सम्भवेद्भिः पदार्थैः सम्भवितानियमेन यथाशक्ति श्रीसूक्तपूजाविधानेन ध्यानावाहनादि षोडशोपचारपूजां करिष्ये आदौ निर्विघ्नेन परिसमाप्त्यर्थं श्रीमहागणाधिपतिपूजां करिष्ये तरङ्गकलशाराधनं करिष्ये कलशङ्गन्धपुष्प अक्षतैरभ्यर्च्य कलशस्य मुखे विष्णुः कण्ठे रुद्रस्समाश्रितः मूले रत्नस्थितो ब्रह्मा मध्ये मातृगणास्पदाः कुक्षौ रसागराः सर्वे भक्तद्वीपावसुन्धरा ऋग्वेदो धेनुर्वेदः सामवेदोऽह्यधर्मणः अङ्गैस्तरीताः सर्वे कलशाम्बुसमाश्रिताः उमाकलशे एषु धावतिपवित्रे मुक्तेर्यज्ञेषु वर्धते आपो वा इदं सर्वं विश्वाभूतान्यापः प्राणावापः प्रणवापोन्नमापमृतमापः सम्राडापो विराडापस्वराडापश्चन्दागुष्यापो ज्योतिगुष्यापो योगुष्यापः सत्यमापः सर्वा देवता आपो भूर्भुवस्वराप ओम् गंगे जयमुने कृष्ण गोदावरी सरस्वती नर्मदे सिन्धु कावेरी योजनेऽस्मिन् सन्निधिं कुरु कावेरी तुङ्गभद्रादि कृष्णवेणी च गौतमी भागीरथी च विख्याताः पञ्चगङ्गाः प्रकीर्तिताः आयान्तु देवपूजार्थमुपदक्षयकारकाः कलशोदकेन पूजाद्रव्याणि सम्प्रोक्ष्य देवं सम्प्रोक्ष्य आत्मानं च सम्प्रोक्ष्य ॐ गणानान्त्वा गणपतिं भवामहे लघुमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदा आनश्चन्द्रन्नोदिभिस्तीरसादरम् अस्मिन् मे श्रीमहागणाधिपतिमावाहयामि स्थापयामि पूजयामि ओमसुनि देवतरस्माद्रक्षपुरः प्राणविहनोऽधेभगं योगपश्येम सूर्यं चरन् तरुणते मृडया आनस्वस्ति मृतं मे प्राणावतमापः प्राणानेवेथा स्थानोपक्वयदे श्रीमहागणाधिपतये नमः स्थिरो भवा वरदो भवा सुमुखो भवा प्रसन्नो भवा स्थिरासनं गुरु ध्यानं वक्रतुण्डमहाकायकोटिसूर्यसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा श्रीमहागणाधिपतये नमः ध्यायामि श्रीमहागणाधिपतिम् आवाहयामि श्रीमहागणाधिपतये नमः नवरत्नहृदयहेमसिंहासनं समर्पयामि श्रीमहागणाधिपतये नमः पादयोः पाद्यं समर्पयामि श्रीमहागणाधिपतये नमः हस्तयोः हस्तेषु अर्घ्यं समर्पयामि श्रीमहागणाधिपतये नमः मुखे रुद्धात्मनीयं समर्पयामि श्रीमहागणाधिपतये नमः औपचारिकस्नानं कूमापोष्ठान ऊर्जेरधातन रहेरणाय चक्षुषे योगश्चकृतमोरसस्तस्य भागे देहनः यदीममादरः स्वारङ्गोयस्यक्षया जगन्मथ आपोजनेथाजनः श्रीमहागणाधिपतये नमः औपचारिकस्नानं समर्पयामि ॐ भद्रङ्करणे शृणुयामदेवाः भद्रं पश्येमाक्षुरीरक्षाः श्रेयस्वागन्दस्तनोभिः व्यशेमदेवैरङ्गाजोः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्योरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्तिः ॐ लं नमस्ते गणपतये त्वमेव प्रत्यक्षं वित्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं दत्तासि त्वमेव केवलं भक्तासि त्वमेव सर्वं कल्पितं ब्रह्मासि त्वं साक्षादात्मासि नित्यं मृतं वच्मे सत्यं वच्मे अवत्वं माम् अवक्तारं श्रोतारं वदातारं कथातारं अवानुतानमशिष्यम् अवपश्चात्ता आदो अवपुरस्ता आदो अवोत्तरात्ता आदो अवदक्षिणात्ता आदो अवदोद्धात्ता आदो अवाधरात्ता आदो सर्वतो मां पाहि पाहि मन्दात् त्वं वाङ्मयस्तञ्जिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दात्मनि योऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वो जायते सर्वं जगदिदं तत्त्वस्तिष्ठति सर्वं जगदिदं गजिरमैष्यति सर्वं जगदिदं वै प्रत्येति त्वं भूमिरापोनलौनिलोनधः त्वं चत्वारि वा आत्मदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारे स्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्सु परो गणादिं वर्णादिं अनुस्वारस्वरतरार्थेन्द्रसिद्धं तारेण रुद्धं एततो मनुस्वरूपं विकारस्तु पूर्वरूपं मकारो मध्यमरूपं अनुस्वारष्टान्तिरूपं बिन्दुरुत्तररूपं नारसन्धानम्
संहिता संधि दिशागणे विद्यागणकर्त्री हेन्दुर्गायत्री सन्ताः गणपतिर्गे पदा ओं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमं कुशधारिणं रतं च वरदो हस्ते विभ्राणं कुशगध्वजं रक्तं ब्रह्मोदरं शूर्पकर्णकं रक्तबालधं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूरितं भक्तानुकम्पिनं देवं जगत्कारणपत्युरम् आविर्भूतं च दृष्ट्यादो रघुते पुरुषात्मम् एवं ध्यायेयो योगी योगिनाम्बरः नमो अपराधपतये नमो गणपतये नमः प्रथमपतये नमस्तेऽस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शुभसुताय वरदमूर्तये नमः भद्रङ्करणे विष्णुयामरेवाः भद्रं पश्येमाक्षरुद्राः स्थिरैरङ्गे एस्तुष्टभागं कस्तनोभिः देवैः रञ्जनायुः वस्तनेन्द्रो वृषवाः वस्तनः पूषाक्षवेदाः वस्तनस्तार्चरिष्टनेमिः वस्तनो बृहस्पतिर्दधातु श्रीमहागणाधिपतये नमः क्षीरेण स्नपयामि ओम अपोहिष्ठवयोस्तान उद्यतधातन महेरणाय वक्षसे योगश्रुतमोरसस्तस्य भार्ये देहनः दधीव मातरः तस्मारङ्गवामभोजस्येक्षया लिम्बथ अपोजने धाजनः श्रीमहागणाधिपतये नमः शुद्धोदकस्नानं समर्पयामि स्नानानन्तरं शुद्धात्मनीयं समर्पयामि ओम अभिवस्त्रागमधराण्यर्जाभिधेनो सुरुधा पूजमानः अभिचन्द्रा भर्तवेनो हिरण्याभ्यस्वान्नधिनो देवसोमः श्रीमहागणाधिपतये नमः वस्त्रं समर्पयामि यज्ञोपवेदं परमं पवित्रं प्रजापतेर्यत् सहजं पुरस्ताद् आयुष्यमप्रियं प्रतिं च शुद्धं यज्ञोपवीतं बलमस्तुतेजः श्रीमहागणाधिपतये नमः यज्ञोपवीतं समर्पयामि वस्त्रोपवीतधारणानन्तरं शुद्धाचमय्यं समर्पयामि गन्धद्वारान्तराधैर्यानित्यपुष्टाङ्गरीशिनी ईश्वरेकं सर्वभूतानां कामिह पक्वये श्रियं श्रीमहागणाधिपतये नमः ओम श्रीगुरुभ्यो नमः हरि ओम महागणाधिपतये नमः सरस्वती नमः श्रीगुरुभ्यो नमः हरि ओम पूर्वोक्तंगुमिष्टायां श्री वाराहि देवतां दस्यां वाराहि देवता प्रीत्यर्थं प्रतिग्रहानुग्रहकटाक्षप्रसादसिद्ध्यर्थं देवी शन्नवरात्र महोत्सवाङ्गत्वेन द्वितीय अभिषेकार्चनं करिष्ये अस्य यजमानस्य गोत्रोद्भवस्य नामधेयस्य हरदस्य गोत्रोद्भवस्य रघुरामकृष्णमाचार्यनामधेयस्य धर्मपत्नी विजयलक्ष्मीनामधेयवत्याः सह कुटुम्बानाम् आयुष्याभिवृद्ध्यर्थं हरतस्य गोत्रोद्भवस्य वरप्रसादनामधेयस्य मालतीनामधेयवत्याः सह कुटुम्बानाम् आयुष्याभिवृद्ध्यर्थं यजमानस्य गोत्रोद्भवस्य अक्षन्द्रायण गोत्रोद्भवस्य श्रीधरनामधेयस्य मौलिकानामधेयवत्याः सह कुटुम्बानां धनञ्जय गोत्रोद्भवस्य विजयलक्ष्मीनामधेयवती नरेशनामधेयस्य कुशलनामधेयस्य सह कुटुम्बानां धनञ्जय गोत्रोद्भवस्य वसंत राघवराजनामधेयस्य पूर्णिमानामधेयवत्याः सह कुटुम्बानां पशुपति गोत्रोद्भवस्य अरुणकुमार वर्मानामधेयस्य हेमलतानामधेयवत्याः सह कुटुम्बानां यजमानस्य जनकुलगोत्रोद्भवस्य चिरञ्जीवी श्रीनिवासनामधेयस्य चान्दरीनामधेयवत्याः यजमानस्य मातुः वेङ्कटरमणानामधेयवत्याः सह कुटुम्बानाम् आयुष्याभिवृद्ध्यर्थं पैडपालगोत्रोद्भवस्य पवनगिरिनामधेयस्य सीतालक्ष्मीनामधेयवत्याः सह कुटुम्बानां इक्ष्वाकुलगोत्रोद्भवस्य रामारावनामधेयस्य राजीनामधेयवत्याः सह कुटुम्बानां मिथुनकुलगोत्रोद्भवस्य साई पद्मराजनामधेयस्य गीतानागवराणीनामधेयवत्याः सह कुटुम्बानां पटालगोत्रोद्भवस्य सत्यरेड्डिनामधेयस्य सह कुटुम्बानां यजमानस्य मुदनोलगोत्रोद्भवस्य मुदनोलगोत्रोद्भवस्य निर्मलारेड्डिनामधेयवत्याः रुचिनामधेयस्य दिव्यानामधेयवत्याः सह कुटुम्बानाम् आयुष्याभिवृद्ध्यर्थं क्षेमस्थैर्यधैर्यभयायुरारोग्य ऐश्वर्याभिवृद्ध्यर्थं यजमानस्य गोत्रोद्भवस्य हरदस्य गोत्रोद्भवस्य परिमि वेङ्कट सत्यसूर्य श्रीहर्षनामधेयस्य आयुष्याभिवृद्ध्यर्थं सह कुटुम्बानां काश्यपगोत्रोद्भवस्य अरविन्द साई श्रीपतिनामधेयस्य सह कुटुम्बानाम् आयुष्याभिवृद्ध्यर्थं गोत्रोद्भवस्य पीवी कन्नलनामधेयस्य सह कुटुम्बानाम् आयुष्याभिवृद्ध्यर्थं यजमानस्य कुसुमसरगोत्रोद्भवस्य राजमहारावनामधेयस्य सह कुटुम्बानां जनकुलगोत्रोद्भवस्य संजीव श्रीनिवासनामधेयस्य सह कुटुम्बानां गौतमसगोत्रोद्भवस्य नवीन बुल्सनामधेयस्य सह कुटुम्बानां यजमानस्य कुत्सगोत्रोद्भवस्य जरमंच विश्वप्रसादनामधेयस्य सह कुटुम्बानां काश्यपसगोत्रोद्भवस्य पसुमर्त्यशेषुबाबुनामधेयस्य सह कुटुम्बानां यजमानस्य गोत्रोद्भवस्य नामधेयस्य कोण्डलगोत्रोद्भवस्य वेङ्कटगिरिबाबुनामधेयस्य सह कुटुम्बानां हरतसगोत्रोद्भवस्य पवनकुमारनामधेयस्य सह कुटुम्बानां कौण्डिन्यं हर्षगोत्रोद्भवस्य भरत कटकं नामधेयस्य सह कुटुम्बानां हरतसगोत्रोद्भवस्य हरिहर श्रीदुर्गा शेषसत्य साई दिव्यतेजनामधेयस्य सह कुटुम्बानां कौण्डिन्यसगोत्रोद्भवस्य कौण्डिन्यसगोत्रोद्भवस्य सुनील कुमार वाल्मीकिनामधेयस्य सह कुटुम्बानां बडगेश्वरगोत्रोद्भवस्य नितिन नरेन्द्रगुप्तानामधेयस्य सह कुटुम्बानाम् आयुष्याभिवृद्ध्यर्थं
जनकुलगोत्रोद्भवस्य रमेशनामधेयस्य धर्मपत्नी सुनीतानामधेयवत्याः लक्ष्मीचन्दनलास्यानामधेयवती भावनानामधेयवती सहकुटुम्बानां ब्रह्मकुलगोत्रोद्भवस्य चन्द्रावतीनामधेयवत्याः सोमवीरवेङ्कटसत्यकिशोरनामधेयस्य वेङ्कटपद्मकामेश्वरीनामधेयवती सहकुटुम्बानां आयुष्यावृद्धं श्रीलकुलगोत्रोद्भवस्य वेङ्कटसत्यनागेन्द्रजयरामनामधेयस्य धर्मपत्नी आशारदानामधेयवत्याः सहकुटुम्बानां सुरेटगोत्रोद्भवस्य श्रीनिवासनामधेयस्य माधवीनामधेयवत्याः धर्मेशनामधेयस्य प्रत्युषानामधेयस्य सहकुटुम्बानां नीलपोळगोत्रोद्भवस्य सत्यनारायणनामधेयस्य स्वर्णानामधेयवत्याः सहकुटुम्बानां किरणकुमारनामधेयस्य वासवीचैतन्यानामधेयवती सहकुटुम्बानाम् आयुष्याभिवृद्ध्यर्थं विष्णुगोत्रोद्भवस्य वेङ्कटनामधेयस्य महालक्ष्मीनामधेयवत्याः धीरजटावधेयस्य हर्षधारणावधेयवत्याः सहकुटुम्बानां जवारस्य मनोवाञ्छावसिद्ध्यर्थं आरुरोत्रोद्भवस्य विजयभास्करनामधेयस्य सन्ध्यानामधेयवती अक्षयानामधेयस्य आद्यानामधेयवत्याः सहकुटुम्बानां क्षेमस्थैर्यधैर्यजयायुरारोग्य ऐश्वर्याभिवृद्ध्यर्थं धर्मार्थकामोक्ष चतुर्विधफलपुरुषार्थसिद्ध्यर्थमजवारस्य गोत्रोद्भवस्य नामधेयस्य गोरिशट्ल गोत्र भारद्वाज गोत्रोद्भवस्य शिवविनोदरामलक्ष्मीनामधेयवती सहकुटुम्बानां मात्रेय गोत्रोद्भवस्य राघवाचार्यनामधेयस्य सहकुटुम्बानाम् आयुष्याभिवृद्ध्यर्थमजवारस्य गोरिशट्ल गोत्रोद्भवस्य पवनकुमारनामधेयस्य सहकुटुम्बानां नागगोत्रोद्भवस्य अरविनामधेयस्य सहकुटुम्बानां निवासग्रिकाल गोत्रोद्भवस्य तरुणजीत सिंह नामधेयस्य सहकुटुम्बानां अक्षिन्द्रायण गोत्रोद्भवस्य श्रीधरनामधेयस्य मोनिकानामधेयवत्याः सहकुटुम्बानां निवासमैनोल गोत्रोद्भवस्य श्रीनिवासनामधेयस्य सहकुटुम्बानां भारद्वाज गोत्रोद्भवस्य जगदीशनामधेयस्य सहकुटुम्बानां प्रसिद्ध गोत्रोद्भवस्य नरेन्द्रकुमारनामधेयस्य सहकुटुम्बानां रेणुगोत्रोद्भवस्य करुणानन्दनामधेयस्य सहकुटुम्बानां शाण्डिल्यस्य गोत्रोद्भवस्य जन्ध्याल वेङ्कटराजशेखरनामधेयस्य सहकुटुम्बानां जवानस्य वाल्मीकिगोत्रोद्भवस्य मुत्यालनामधेयस्य सहकुटुम्बानाम् आयुष्याभिवृद्ध्यर्थं क्षेमस्थैर्यधैर्यविजयाभयायुरारोग्य ऐश्वर्याभिवृद्ध्यर्थं सर्वेषां भक्तजनानां गोत्राणां नामधेयानाम् आयुष्याभिवृद्ध्यर्थं श्रीवाराही प्रत्यङ्गरा शरन्नवरात्रिमहोत्सवाङ्गत्वेन द्वितीयदिवसे प्रातःकालाभिषेकसहस्रनामार्चनं करिष्ये। वराह्यम्बायै नमः ध्यायामि ओं हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रामिरण्मयीं लक्ष्मीं जातवेदो महावः वराह्यम्बायै नमः अवाहयामि ओं तां महावः जातवेदो लक्ष्मी परमगामिनीं यस्यां हिरण्यं लिङ्गेशङ्गामष्टं पुरुषाणां वराह्यम्बायै नमः नवरत्नहृदयं महाजनं समर्पयामि ओं अश्वपूर्वां रथमध्यामस्तनारामोदिनी श्रियं देवी भगवत्वये श्रीमादेवी सदा वराह्यम्बायै नमः पादयोः पाद्यं समर्पयामि पादयोः पाद्यं समर्पयामि ॐ कां दोस्थितां हिरण्यप्राकारामार्द्राञ्जलम्बीं धृतां दर्पयन्तीं पद्मे स्थितां पद्मवर्णां कामिहो भक्वये श्रियं वराह्यम्बायै नमः हस्तेषु अर्घ्यं समर्पयामि ओं चन्द्रां प्रभातां यशसाचिमन्तीं श्रियं लोके देवदृष्टावतारां कामपुङ्गनीं शरणमहं प्रपद्ये लक्ष्मीर्मेण सुधां वामृणे वराह्यम्बायै नमः भातुणीयं समर्पयामि ओं आदित्यवर्णे रघुदोषजातो वनस्पतिस्तववृक्षोपविवाह तस्य फलानि प्रदानि दन्तमजानायाश्वभाग्या लक्ष्मीः वराह्यम्बायै नमः मधुपर्कं समर्पयामि मधुपर्कं समर्पयामि
स्नानम् बहेरणाय चक्षसे योवश्वतमोरसस्तस्य भाजे देहनः उषधीरिव मातरः तस्मा अरङ्गमामभो यस्यक्षयाय जिन्वथ आपो जलयथा जनः पराकिम्बाणी नमः औपचारिकस्नानं समर्पयामि ॐ आप्यायस्व समे कृते विश्वतः सोमवृष्णिजं भवाभाजस्य सङ्गथे प्रतिक्रामन्नो अकानिषन्दिष्मानस्मस्य वाजिनः रभिणो मुखाकरत्प्रण आयुगोषितारिषतु शुक्रमधिज्योतिरसितेजोति देवो वत्सविदोत्पनात्मच्छिद्रेण पवित्रेण वधो सूर्यस्य रश्मिभिः मधुभातारतारते मधुक्षरन्ति सिन्धवः आद्भिर्नः सन्तोषधीः मधुरक्तमुतोषधि मधुमत्पार्थिवकुमृतः मधुद्यौरस्तु नः पिता मधुवान्नो वनस्पतिर्मधुवागुमस्तु सूर्यः वाग्भिर्गावो भवन्तु नः स्वादुष्पवस्पतिभ्याय जन्मने स्वादुरिन्द्राय जुहवीतु नाम्ने स्वादुर्मित्राय वरुणाय वायवे बृहस्पतये मधुमागुम्मदाभ्यः या फलिनेर्या अफला अपुष्पायाश्च पुष्पिणीः बृहस्पतिप्रसूतास्तानो मुञ्जन्वगुंहसः ॐ भद्रं कर्णे विष्णुयामदेवाः ब्रह्मस्येमाक्षभृजत्राः स्थिरेरङ्गे स्तुष्ट्वाकुन्दस्तनोभिः यजेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो हरिषणेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्ति शान्ति शान्तिः नमो ब्रह्मणे नमो अस्मत्तये नमः पृथिव्यै नमः ओषधीभ्यः नमो वाचे नमो वाचस्पतये नमो विष्णवे बृहते करोमि ॐ शान्ति शान्ति शान्तिः नमो वाचे जातो दिता जातारदिता तस्यै वाचे नमो नमो वाचे नमो वाचस्पतये नमः ऋषिभ्यो मन्त्रकृभ्यो मन्त्रपतिभ्यो महामानुषयो मन्त्रकृतो मन्त्रपतयः परा दुर्माहृषीः मन्त्रकृतो मन्त्रपदी परादां वैश्वदेवीं वाचमुद्यासकं शिवामदष्टाञ्जुष्टान् देवेभ्यः शर्मवेद्यौ शर्मपृथिवी धर्मचन्द्रश्च धर्म ब्रह्म प्रजापति भूतं वदिष्ये भुवनं वदिष्ये तेजो वदिष्ये षो वदिष्ये तपो वदिष्ये ब्रह्म वदिष्ये सत्यं वदिष्ये अहमिदमुपस्तरणमुपस्तृण उपस्तरणं मे प्रजायै पशूनां भूजादुपस्तरणमहं प्रजायै पशूनां भूजातं प्राणापानो मृत्योर्मापादं प्राणापानो मामाहादिष्टं मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुवदीयं देवेभ्यो वाचमुद्यासकं शुश्रूषेण्याः मनुष्येभ्यस्तं मा देवा अवन्तु शोभायै नमो वदन्तु ॐ शान्तिः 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 ॐ शन्नो वातः पवतां मातरिष्वा जन्नस्तवतु सूर्यः अहानिशं भवन्तु नश्य गोरात्रिः प्रतिधीरतां समुदानो न्यच्छतुजमादित्यौदेतुनः शिवारश्चन्दमा भवसुरेकाधरस्वती आदेव्यो वसन्तृषि विडायि वास्त्वजिवास्त्वमत्वास्तु मन्तो भूयास्म वावास्तो अस्थिस्मह्य वास्तु स भूयाद्यो अस्वान्वेत्सि प्रतिष्ठासि प्रतिष्ठावन्तो भूयास्म प्रतिष्ठाया आस्थिस्मह्य प्रतिष्ठः स भूयाद्यो अस्वान्वेत्सि अवातवाहि भेषजं विवातवाहि यद्रपः भगो हि विश्वभेषजो देवानां दूतकीयसे आग्मौ वातौ वात आसिन्धोरापरास्तः आवादुपराण्यो वातु यद्रपः ततो वातते गृहे वृतस्य निधनेदः ततो नो देहि जीवसे ततो नो देहि भेषजं ततो नो महापः वात आवातु भेषजं शम्भोर्मजो भूर्णो हृदये प्रण आयोगोषितारिषतु इन्द्रस्य गृहोसितं वा प्रपद्ये सपुश्राश्वः सह जन्मे अस्तु तेन भूः प्रपद्ये भुवः प्रपद्ये सुवः प्रपद्ये भूर्भुवः सुवः प्रपद्ये वायुं प्रपद्ये नार्तान् देवतां प्रपद्ये स्मानमाकनं प्रपद्ये प्रजापतेर्ब्रह्मकोशं ब्रह्म प्रपद्य ॐ प्रपद्ये अन्तरिक्षं मौर्वन्तरं बृहदग्नयः प्रभवताश्चर्यावातः स्वस्त्या स्वस्तिमान्तया स्वस्त्या स्वस्तिमानसानि प्राणापानो मृत्योर्मापादं प्राणापानो मामाहादिष्टं
मयि मेधां मयि प्रजां मयि यज्ञस्तेजो दधातु मयि मेधां मयि प्रजां मयि इन्द्रियं दधातु मयि मेधां मयि प्रजां मयि सूर्यो राजो दधातु दिभिरक्तभिः परिवारमस्माननिष्ठेभिरश्विना सौभगेभिः तन्नो मित्रो वरुणो मामहन्तावदिति सिन्धः पृथिवीमुदद्यौः कयानश्चित्र आभुवधूति सदा पृथः सखा कयासतिष्ठजावृता कस्त्वा सत्योमदानां मधुहेष्टो मत्सहन्नतः दृढातिदारुदेवसु रवीषुणस्सखीनामविताजरितॄणां शतम्भवास्युतिभिः वयस्सु परिणापसेतु इन्द्रं प्रियमेधार्षयो नाथमानाः अपद्भान्तपूर्णैः पूर्धिचक्षुर्मुध्यस्पान्निधयेव बद्धान् शन्नो देवीरभिष्टय आपो भवन्तु पीतये शल्योरभिस्रवन्तुनः ईशानावार्याणां शयन्तीश्चर्षणीनाम् अपोयासामि भेषजम् सुमित्रा न आप ओषधयः सन्तु दुर्मित्रास्तस्मै भूयासुभ्योऽस्मान् च वयं विश्वः आपोहिष्ठामयो भुवस्तान ऊर्जे दधातन अहेरणाय चक्षसे योगशिवतमोरभस्तस्य भागे देहनः जगतीरिवमातरः तस्मा अरङ्गवापभो यस्य क्षयाय बिम्बथ आपो जलयखादनः पृथिवी शान्ताघाग्निना शान्ताघा मेधान्ता विषगोषमयत् मन्तरिष्वगोषान्तं तद्वायुना शान्तं तन्मे शान्तगोषितगोषमयत् यो शान्ताघादित्येन शान्ता मे शान्ता पृथिवी शान्तिरन्तरिक्षगोषान्तिर्द्यौश्चान्तिरवायुश्चान्तिरवान्तरदिशाश्चान्तिरमणस्पतयश्चान्तिरौषधयश्चान्तिरक्षत्रान्तिरब्रह्मशान्तिर्ब्राह्मणशान्तिः पुरुषशान्तिर्ब्राह्मणशान्तिश्शान्तिरेवशान्तिश्शान्तिर्मे अस्तु शान्तिः सर्वशान्त्यामत्यन्तिपदे चतुष्पदे शान्तिं करोमि शान्तिर्मे अस्तु शान्तिः एह श्रीश्रीश्चतुतिश्चतपो मेधा प्रतिष्ठा श्रद्धा सत्यं धर्मश्चैतानि मोत्तिष्ठन्तमनुत्तिष्ठन्तु मामकुश्रीश्च श्रीश्चतपो मेधा प्रतिष्ठा श्रद्धा सत्यं धर्मश्चैतानि मामाहादिषुः दारिणास्वादिषो दोषधीनाकुम्रसेनोत्पर्जन्यस्य दुष्पेनोदस्तावमृताकुम् अनु तच्चक्षुर्देवहितं पुरस्ताच्छुक्र उत्सरद् अस्येम शरदशरं जीवेम शरदशरं नन्दाम शरदशरं मोदाम शरदशरं शृणवाम शरदशरं प्रप्रवाम शरदशरमजीतास्याम शरदशरं जोक्षसूर्यं दृशेन युगगान् महतोर्णवा बिभ्राजमानस्य ऋणस्य मध्यात् समादृशभो लोहिताक्षः सूर्यो विपत्तिन्मनसा पुनादु ब्रह्मणश्चोतन्यधि ब्रह्मण आनेस्थो ब्रह्मण आवपनमति धाविधेनं पृथिवी ब्रह्मणामहि महदन्तरिक्षं दिवन्दाधारं शिवीकुं सते भाव्यदहं ते वेदकदहं धारयामि मामद्वेदो दिविस्रसतु वेदामनीषे माविषितागुणसमीचीभूतस्य भव्यस्यावरुद्धि सर्वमायुरयामि सर्वमायुरयामि आभिर्वीर्भिर्यवतो न पूर्णमाप्याय हरिभो वर्धमानः भूयिष्ठभाजो अथधे श्याम ब्रह्म प्रापाविश्वतन्नो महासीद शान्ति शान्ति शान्तिः अन्वादिन्दामे विभाप्रदामायुद्धनञ्च ॐ शान्ति शान्ति शान्तिः तच्छयोधातुमीमहे गादियज्ञाय गादियज्ञपदये देवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातु भेषजं तन्नो अस्तु द्विपदे चतुष्पदे ॐ शान्ति शान्ति शान्तिः तन्नो मित्रश्चं वरुणः तन्नो भवत्परिषभः तन्नो इन्द्रो बृहस्पतिः तन्नो विष्णुर्विक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्ति शान्ति शान्तिः सहनावतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु महाविद्विषावहै ॐ शान्ति शान्ति शान्तिः सहनावतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु महाविद्विषावहै
ओम शांति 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 सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ओम शांति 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 भूमिर्भौम्नाद्यौर्वरिणान्तरिक्षं महित्वा उपस्थे देव्यदिदेक्तिमन्नादमन्नाद्याजातधे आयङ्गौ सृष्टिरक्रमे दशरन्मातरं पुनः वितरञ्च प्रयन् सुवः विपुंशद्धामविराजति वाक्पतङ्गाय शिश्रिये प्रत्यस्य वहद्युभिः अस्य प्राणादपानत्यन्तश्चरतिरोचनः यक्षन्महिषस्वः यद्वा क्रुद्धः परोपमञ्जनाय तवत्या विकल्पमग्ने तत्तव गुणस्तोऽस्ति प्रजापति यत्ते मन्युपरोक्तस्य पृथिवीमनुदध्वसे आदित्या विश्वे रक्षे वासवस्य समाभरन् मेदिनी देवी वसुन्धरा स्यात् वसुधा देवी वासुकी ब्रह्मवर्चसः पितॄणां श्रोत्रं चक्षुर्मनः देवी हिरण्यगर्भिणी देवी प्रसूपरी प्रतने सत्याजने सीधा समुद्रवती सावित्री आनो देवी मध्यङ्गी शृङ्गे शृङ्गे यज्ञे यज्ञे विभीषणी इन्द्रपत्नी व्यापिनी सरसिजतिः वायुमती जलशयनी स्वयन्धा राजा सत्यम्भो परिमेदिनी गोपरिधत्तङ्गाय विष्णुपत्नीं महीं देवीं माधवीं माधवप्रियां लक्ष्मीं प्रियसखीं देवीं नमाम्यस्युतवल्लभां धनुर्धराय विद्महे सर्वविद्यै च धीमहि तन्नो धरा प्रचोदयात् श्रोणामृतस्य गोपां पुण्यामस्या पूर्णोमि वाकं महीं देवीं विष्णुपत्नीमधूर्यां प्रतीचीमेनागो हविषा यजामः त्रेधा विष्णुरुगायो विचक्रमे महीं दिवं पृथिवीमन्तरिक्षं तच्छ्रोणैरिश्रव इच्छमानः पुण्यपुष्णो दैर्यमानाय गृह्णति दुःक्षराणि वेषणी यच्छानः शर्म सप्रथाः अदितिर्देवागन्धर्वामनुष्याः पितरोऽसुरास्तेषां सर्वभूतानां मेदिनी महता महिषा सावित्री गायत्री जगत्यशुभे पृथ्वी बहुला विश्वाभूता कतमाकाया साहर्गेत्यमृतेवधिष्ठः इक्षुषा यवसस्य फलाध्ये परिणातपरुषोभितमूले स्वर्णरत्नमणिमण्डपमध्ये चिन्तयेत् सकललोकधैर्यीं श्यामां विचित्रां नवरत्नभूषितां चतुर्भुजां दुर्गवयोधरान्वितां नीवराक्षीं नवजालिमञ्जरीं सुतन्वधानां शरणं भजामहे सत्त्वमिवतित पुनापुनन्तो यत्र धीरा मनसा वातमग्नः अत्रासखा यस्तस्यानि जानते भद्रीशां लक्ष्मीर्निहिताधिदासी प्रणो देवी सरस्वती वाजेभिर्वादिनीवती धीनामवित्र्यवतु गौरीमिमाय सलिलानि तक्षद्येकपदी द्विपदी सा चतुष्पदी अष्टापदी नवपदी बभूवति सहस्राक्षर परमेभ्यो वन् ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देशङ्गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनाथप्रबोधिनीं श्रियं देवीं वक्वये श्रीर्मा देवी विशदां तां सोऽस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहो वक्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवदुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये अलक्ष्मीर्वेणस्य तां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तमायान्तरायाश्च उपैतुमान् देवदखः कीर्तिश्च मणिनादः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे शुक्तिपातामलान्येष्टावलक्ष्मीर्नाशयाम्यहम् अभूतिमतवृद्धिं च सर्वान् निर्णद मे गृहात् गन्धद्वारान्दुराधरिषां नित्यपुष्टान्तरीषिणीं ईश्वरीं सर्वभूतानां तामिहो वक्वये श्रियं श्रीर्मे भजतु अलक्ष्मीर्मे नश्यतु वनदः काममाकूतिं वातः सत्यमशीमहि
पशूनागं रूपमन्नस्य मयि श्रीश्रयदायशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपश्रयन्तु स्निग्धानि जिक्लीतवसमे गृहे निजदेवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः आर्द्रां यः करिणीं यष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽश्वान्विन्देयं पुरुषानहं महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् ॐ पावकानः सरस्वती वाजेभिर्वाजिनीवति यज्ञं वष्टधियावतुः चोदयित्री सुमृतानां चेतं ते सुमतीनां यज्ञं दाधे सरस्वती महो अर्णः सरस्वती प्रचेतयति केतुना धियो विश्वाविरादिति अम्बीतमे नदीतमे देवीतमे सरस्वती अप्रशस्ता इवस्वधि प्रशस्तिमं वनस्कृधि आनो दिवो बृहतः पर्वतादा सरस्वती यजतागन्तु यज्ञं हवन् देवी जुषाना कृताची षड्मान्नो वाचमुषधी शृणोतु वाग्देव्यै च विद्महे सर्वसिद्ध्यै च धीमहि तन्नो वाणी प्रचोदयात् ॐ ऐं ग्लौं ऐं ॐ नमो भगवति वार्तालि वार्तालि वाराहि वाराहि वराहंहि वराहंहि ऐं ग्लौं ऐं अन्धे अन्धिनि नमः वृन्धे वृन्धिनि नमः जम्भे जम्भिनि नमः मोहे मोहिनि नमः स्तम्भे स्तम्भिनि नमः ऐं ग्लौं ऐं सर्वदुष्टप्रदुष्टानां सर्वेषां सर्ववाक्चित्तचक्षुर्भगतिजिह्वास्तम्भनं कुरु गुरु शीघ्रं वश्यं कुरु गुरु ऐं ग्लौं ऐं ठः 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 ऐं हुं स्वाहा वराहमुख्यै विद्महे दण्डनाथायै धीमहि तन्नो हरिः प्रचोदयात् वाराह्यं वायै नमः उपैतुमान् देवतः कीर्तिष्टमनिनादः प्रादुर्भूतोऽस्मि राज्येऽस्मिन् कीर्तिमृद्धिं ददातु मे वाराह्यं वायै नमः शुद्धोदकस्नानं समर्पयामि स्नानानन्तरं शुद्ध आचमनीयं समर्पयामि स्नानानन्तरं शुद्ध आचमनीयं समर्पयामि ॐ क्षुद्विवासामलान्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वाण्यर्नुगमे गृहात् वाराह्यं वायै नमः वस्त्रं समर्पयामि ॐ गन्धद्वारान्तुराधरिषान्नित्यपुष्टाङ्करीषिणीं ईश्वरीकुं सर्वभूतानां तामिहोपक्वये श्रियं वाराह्यं वायै नमः उपवीतं समर्पयामि वस्त्र उपवीतधारणानन्तरं शुद्ध आचमनीयं समर्पयामि ॐ गन्धद्वारा श्रीर्मे भजतु अलक्ष्मीर्मे नश्यतु वाराह्यं वायै नमः सर्व आभरणानि समर्पयामि मनसः काममाकूतिं वाचः सत्यमशीमहि पशूनागं रूपमन्यस्य मयि श्रीश्रयदायतः वाराह्यं वायै नमः दिव्यश्रीगन्धनं समर्पयामि ॐ कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीं वाराह्यं वायै नमः हरिद्रन्तमजानीतं देवी कल्याणदायिनी सौभाग्यवर्धनं दिव्यं ददामि हरवल्लभे कुङ्कुमं शोभनं दिव्यं सर्वदा मङ्गलप्रदं दयानीतं महादेवी तुभ्यं दास्यामि सुन्दरि अङ्गुलीलेपनं समर्पयामि ॐ गौर्यै नमः ॐ पद्मायै नमः ॐ शिक्ष्यै नमः ॐ मेधायै नमः ॐ देवसेनायै नमः ॐ स्वधायै नमः ॐ स्वाहायै नमः ॐ मातृभ्यो नमः ॐ लोकमातृभ्यो नमः ॐ धृत्यै नमः ॐ तुष्ट्यै नमः ॐ पुष्ट्यै नमः ॐ आत्मनः कुलदेवतायै नमः ॐ ब्राह्म्यै नमः ॐ माहेश्वर्यै नमः ॐ कौमार्यै नमः ॐ वैष्णव्यै नमः ॐ वाराह्यै नमः ॐ इन्द्राण्यै नमः ॐ चामुण्डायै नमः श्रीसाङ्गसपरिवार वाराह्यं वायै नमः नानाविध परिमलपत्रपुष्प अक्षतान् समर्पयामि ॐ आपस्रजन्तु स्निग्धानि चिक्लीतवसमे गृहे निजदेवीं मातरं प्रियं वा वाराह्यं वायै नमः
वराह्यम्बायै नमः साक्षात् दीपं दर्शयामि धूपदीपानन्तरं शुद्ध आचमनीयं समर्पयामि ॐ आर्द्रां यः करिणीं यष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः वराह्यम्बायै नमः ॐ ताम् आपः जातवेदो लक्ष्मीपरपगामिनीं यस्यां हिरण्यं प्रभूतं गावोधास्योश्वां विन्देयं पुरुषानहं वाराह्यम्बायै नमः ताम्बूलं समर्पयामि ताम्बूलदर्पणानन्तरं शुद्ध आचमनीयं समर्पयामि नीराजनं दर्शयेत् ॐ हिरण्यपात्रं वधो ददाति तथा ब्रह्मणमुपहरति तथैव यजमान आदित्येनो ददाति वराह्यम्बायै नमः साक्षात् कर्पूरनीराजनं दर्शयामि नीराजनानन्तरं शुद्ध आचमनीयं समर्पयामि जगदम्ब विश्वपालिनी माता की जय ॐ जातवेदसे सुरवाम सोमवराते यतो निदहाति वेदः सनः परुषदति दुर्गाणि विश्वानावेव सिन्धुन्दरितात्यग्निः ॐ वराहमुखे विद्महे दण्डनाथानि धीमहि तन्नो अरिघ्यः प्रचोदयात् दिव्यस्वर्णमन्त्रपुष्पाञ्जलिं समर्पयामि आत्मप्रदक्षिणनमस्कारान् समर्पयामि यस्याः स्तुत्यागनामोक्त्यारभः पूजाक्रियादिषु गुणं सम्पूर्णदाय्यानि सत्योमन्देन मच्छिदं मन्त्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वरि यत्पूजितं मया देवी परिपूर्णं तदस्ते मया कृतपूजया शरण्नवरात्रोत्सवाख्ये कर्मणि द्वितीयदिवस प्रातःकालसमये यदायक्ति श्रीसूक्तपूजाविधानेन षोडशोपचारपूजया भगवती सर्वात्मिका बालाहि देवता सुप्रीता सुप्रसन्ना वरदा भवतु एतत्फलं श्रीपरमेश्वरार्पणमस्तु जगदम्ब विश्वपालिनी माता की जय उपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीरसादनं प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामवित्र्यवतु गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः ॐ प्रातरग्निं प्रातरिन्द्रगं हवामहे प्रातर्मित्रावरुणः प्रातरश्विनः प्रातर्भगं भूषणं ब्रह्मणस्पतिं प्रातः सोम उत रुद्रगुं हुवेम प्रातर्जितं भगमुग्रगुं हुवेम वयं पुत्रमतिदेर्यो विधत्ता आध्रश्चिद्यं मन्यमानस्तुरश्चिद्राजादित्यं भगं भक्षीत्याह भगप्रणेतर्भगसत्यराधो भगेमान्धियमुत वददन्नः भगप्रणोदनयगोभिरश्वैर्भगप्रणुभिर्नुवन्तस्याम उदेदानीं भगवन्तस्यामोदप्रपित्व उत मध्ये अह्नाम् उतोदिदामघवन् सूर्यस्य वयं देवानागं सुमतो स्याम भग एव भगवागुम् अस्तु देवास्तेन वयं भगवन्तः स्याम तन्वा भगदर्भ इच्छो हवीमितनो भगपुर एता भवेह समध्वरा योषसो नमन्तदधिक्रावे वजुतये पदाय अर्वाचीनं वसुविदं भगन्योरथमिवाश्वा वाजिन आवहन्तु अश्वावतीर्गोमतीर्णपुषासो वीरवतीः सदमुच्छन्तु भद्राः सन्दुहाना विश्वतः प्रवेणा स्वस्तिभिः सदा नः व्योमा आग्ने भागिनगुं सन्तमथा भागं चिकीर्षति अभागमग्नेदं कुरु मामग्ने भागिनं कुरु स्वाहा भाग्यदेवतायै नमः ॐ देवीं वाचमदरेर्देवास्तां विश्वरूपाः पशवो वदन्ति सा नो मन्त्रे समूर्जन्दुहानाधेनुर्वागस्मानुपसुष्टुसैतु अयं मुहूर्तस्मुहूर्तोऽस्तु यशिवो नाम रूपाभ्यां या देवी सर्वमङ्गला तयोः संस्मरणात् पुंसां सर्वतो जयमङ्गलं
शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपते इन्द्रियं स्मरामि यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतर्ध्रुवाणि तिरुपतिर्मम कृते सकलकल्याणभाजनं यत्र जायते पुरुषस्तवदन् नित्यं प्रजामि शरणं हरिं सर्वदा सर्वकार्येषु नास्ति तेषां मङ्गलम् येषां हृदिस्थो भगवान् मङ्गलायतनं हरिः लाभस्तेषान्ययस्तेषां कुतस्तेषां पराभवः येषामिन्दीवरश्यामो हृदयस्थो जनार्दनः आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणी नमोऽस्तुते श्रीलक्ष्मीनारायणाभ्यां नमः उमामहेश्वराभ्यां नमः कालीहिरण्यगर्भाभ्यां नमः श्रुतिपुरन्दराभ्यां नमः अरुन्धतीवसिष्ठाभ्यां नमः श्रीसीतारामाभ्यां नमः इष्टदेवताभ्यो नमः कुलदेवताभ्यो नमः रामदेवताभ्यो नमः स्थानदेवताभ्यो नमः अस्मत्कर्माङ्गप्रधानदेवताभ्यो नमः मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव अतिथिदेवो भव अपवित्रः पवित्रो वा सर्वावस्थाङ्गतोऽपि वा यस्परेत् पुण्डरीकाक्षं सबाह्याभ्यन्तरश्रुतिः द्वारा श्री परमेश्वर उद्दिश्य श्री परमेश्वर प्रीत्यर्थम शुभे शोभने मुहूर्ते श्री महाविष्णोराग्नेजा प्रवर्तमानस्याद्य ब्रह्मणः द्वितीयपरार्धे श्वेतपराः कल्पे वैवस्वतं मन्त्रे कलियुगे प्रथमपादे भूद्वीपे भारतवर्षे भरतखण्डे वेदो दक्षिणदिग्भागे श्रीशैलस्य वायव्यप्रदेशे कृष्णागोदावरयोर्मध्यदेशे समस्तदेवता ब्राह्मण हरिहर गुरुचरणसन्निधौ अस्मिन् वर्तमानव्यावहार वाराहीदेव्याः सन्निधौ समस्तदेवता ब्राह्मण हरिहर गुरुचरणसन्निधौ अस्मिन् वर्तमानव्यावहारगणान्द्रमानेन स्वस्ति श्री क्रोधिनाम संवत्सरे दक्षिणायने शरदृतो आश्वीजमासे शुक्लपक्षे द्वितीयायां भृगुवासरे चित्तानक्षत्रे वैधृतिनामयोगे शुभकर्ण एवं गणविशेषणविशिष्टायां शुभतिथौ श्रीपरमेश्वरमुद्दिश्य श्रीपरमेश्वरप्रीत्यर्थं नानागोत्राणां नानानामधेयानां सर्वेषां भक्तजनानाम् आयुष्याभिवृद्ध्यर्थं धर्मग्लान्यधर्माभ्युत्थाननिवृत्तिपूर्वकधर्मसंस्थापनद्वारा प्राणसद्भावविश्वकल्याणसिद्ध्यर्थं श्रीदाङ्गसपरिवारवाराहीदेव्याः प्रीत्यर्थं शरन्नवरात्रोत्सवाख्ये कर्मणे द्वितीयदिवस प्रातःकालसमये सम्भवद्भिः द्रव्यैः सम्भविद्भिः पदार्थैः सम्भविता नियमेन यथाशक्ति श्रीसूक्तपूजाविधायध्यानावाहनादि षोडशोपचारपूजां करिष्ये आदौ निर्विघ्नेन परिसमाप्त्यर्थं श्रीमहागणाधिपतिपूजां करिष्ये तरङ्गकलशाराधनं करिष्ये करसङ्गन्धपुष्प अक्षतैरभ्यर्च्य कलशस्य मुखे विष्णुः कण्ठे रुद्रस्समाश्रितः मूले रत्नस्थितो ब्रह्मा मध्ये वा त्रिगुणास्पदाः कुक्षौ रसागराः सर्वे सप्तद्वीपावसुन्धरा ऋग्वेदो यजुर्वेदः सामवेदोऽक्षधर्मणः अङ्गैश्वरीराः सर्वे कलशाम्बुसमाश्रिताः उमाकलशे एषु धावरिपवित्रे मुक्तेर्यज्ञेषु वर्धते आपो वा इदं सर्वं विश्वाभूतान्यापः प्राणावापः पुनवापो सम्राडापो विराडापस्वराडापश्चन्दागुष्यापो ज्योतिगुष्यापो योगुष्याप सत्यवाप सर्वा देवता अपो भूर्भुवस्वराप ओम गंगे यमुने कृष्ण गोदावरी सरस्वती नर्मदे सिन्धु कावेरी योजनेऽस्मिन् सन्निधिं कुरु कावेरी तुङ्गभद्रादि कृष्णवेणी च गौतमी भागीरथी च विख्याताः पञ्चगङ्गाः प्रकीर्तिताः आयान्तु देवपूजार्थं दक्षयकारकाः कलशोदकेन पूजाद्रव्याणि सम्प्रोक्ष्य
देवं सम्प्रोक्ष्य आत्मानं च सम्प्रोक्ष्य ॐ गणानान्त्वा गणपतिं भवामहे भूमिनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदा आनश्चन्दन्नोदिभिस्तीरसादनम् अस्मिन् मे श्रीमहागणाधिपतिमावाहयामि स्थापयामि पूजयामि मम सुनिदेवतरस्माद्रक्षस्तुनः प्राणमेनो देवम् योगपश्येम सूर्यं चरन् तरुणं देवया स्वस्ति मृतं मे प्राणावतमापः प्राणानेवेधा स्थानमपक्वयदे श्रीमहागणाधिपतये नमः स्थिरो भवा वरदो भवा सुमुखो भवा प्रसन्नो भवा स्थिरासनं गुरु ध्यानं वक्रतुण्डमहाकाय कोटिसूर्यसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा श्रीमहागणाधिपतये नमः ध्यायामि श्रीमहागणाधिपतिम् आवाहयामि श्रीमहागणाधिपतये नमः नवरत्नहृदयहेमसिंहासनं समर्पयामि श्रीमहागणाधिपतये नमः पादयोः पाद्यं समर्पयामि श्रीमहागणाधिपतये नमः हस्तयोः हस्तेषु अर्घ्यं समर्पयामि श्रीमहागणाधिपतये नमः मुखे धात्मनीयं समर्पयामि श्रीमहागणाधिपतये नमः औपचारिकस्नानं ओमापोष्ठान ऊर्जेरधातन अहेरणाय चक्षुषे योगश्चकतमोरसस्तस्य भारे देहनः यदीवमातरः स्मारङ्गोभयस्यक्षया जगन्मथ आपोजनयथाजनः श्रीमहागणाधिपतये नमः औपचारिकस्नानं समर्पयामि ॐ भद्रङ्करणे हृष्णयामदेवाः भद्रं पश्येमाक्षपदीरत्राः श्रेयस्वागमनस्तनोभिः व्यशेमते वैरङ्गिराजोः स्वस्तिन इन्द्रो वृद्धश्रवाः स्वस्तिनः पूषा विश्ववेदाः स्वस्तिनस्तार्क्ष्योरिष्टनेमिः स्वस्तिनो बृहस्पतिर्दधातु ॐ शान्तिः ॐ लं नमस्ते गणपतये त्वमेव प्रत्यक्षं वित्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं भर्तासि त्वमेव केवलं भर्तासि त्वमेव सर्वं कल्पितं ब्रह्मासि त्वं साक्षादात्मासि नित्यमृतं मत्वे सत्यं वच्मि अवत्वं माम् अवस्तारं श्रोतारं वदातारं वधातारम् अवानुतानम वशिष्यम् अवपश्चात्ता आदो अवपुरस्ता आदो अवोत्तरात्ता आदो अवदक्षिणात्ता आदो अवदोर्ध्वात्ता आदो अवाधरात्ता आदो सर्वतो मां पाहि पाहि नमन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दात्मति योऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वजायते सर्वं जगदिदं तत्त्वतिष्ठति सर्वं जगदिदं वैश्यति सर्वं जगदिदं वै प्रत्येति त्वं भूमिरापोदलौनिलोलभाः त्वं चत्वारि वा आत्मदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारे स्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्सुवरो गणादिं भूरोमुच्चार्यवर्णादिं मनुस्वारस्वरतःर्थेन्दुरसितं तारेणरुद्धं एततो मनुस्वरूपं विकारस्तु पूर्वरूपं मकारो मध्यमरूपं मनुस्वारष्टान्तिरूपं बिन्दुरुत्तररूपं नारसन्धानम् संहिता सन्धिः जागरेण विद्यागणकर्जुहेन्दुरुद्रायत्री शन्तः गणपतिर्देवता ॐ गणपतये नमः ग्रन्थाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं वाशमं कुशधारिणं रतं च वरदो हस्तेर्बिभ्राणं कुशगध्वजं रक्तं ब्रह्मोदरं शूर्पकर्णकं रक्तबालकं रक्तगन्धानुयुक्ताङ्गं रक्तपुष्पैः सुपूरितं भक्तानुकम्पिनं देवं जगत्कारणवच्चिरम् आविर्भूतं च दृष्ट्यादो रघुते पुरुषात्मम् एवं ध्यायति योगिनाम्बरः नमो अपराधपतये नमो गणपतये नमः प्रथमपतये नमस्तेऽस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शुभसुताय वरदमूर्तये नमः भद्रं कर्णे विष्णुयामदेवाः भद्रं पश्येमाक्षपदीमित्राः स्थिरे रङ्गे स्तुष्टुभागं तस्तनोभिः विषेम देवैः रञ्जनायोः स्वस्तिनेन्द्रो वृद्धश्रवाः स्वस्तिनः पूषा विश्ववेदाः स्वस्तिनस्तार्क्ष्योरिष्टनेमिः स्वस्तिनो बृहस्पतिर्दधातु श्रीमहागणाधिपतये नमः क्षीरेण स्नपयामि ॐ अपोहिष्ठावयोस्तान उद्यतधातन महेरणाय वक्षसे योगश्चितमोदहस्तस्य भागे देहनः दधीव मातरः तस्मारङ्गमामभोजस्येक्षया लिम्बथ अपोजनेधाजनः श्रीमहागणाधिपतये नमः शुद्धोदकस्नानं समर्पयामि स्नानानन्तरं शुद्धात्मनीयं समर्पयामि ॐ अभिवस्त्रा आत्मधराण्यर्दाविधेनो सुदृढा पूजमानः अभिचन्द्रा भर्तवेनो हिरण्याभ्यस्वान्नधिनो देवसोमः श्रीमहागणाधिपतये नमः वस्त्रं समर्पयामि यज्ञोपवेदं परमं पवित्रं प्रजापतेर्यत् सहजं पुरस्ताद् आयुष्यमप्रियं प्रतिमुञ्चशुद्धं यज्ञोपवीतं बलमस्थितेजः श्रीमहागणाधिपतये नमः यज्ञोपवीतं समर्पयामि वस्त्रोपवीतधारणानन्तरं शुद्धात्मनीयं समर्पयामि गन्धद्वारान्पुराधैर्यानित्यपुष्टाङ्गरीशिनी ईश्वरेकं सर्वभूतानां कामयोगपये श्रियं श्रीमहागणाधिपतये नमः ओम श्रीगुरुभ्यो नमः हरि ओम महागणाधिपतये नमः सरस्वती नमः श्रीगुरुभ्यो नमः हरि ओम पूर्वोक्तङ्गुमिष्टायां श्रीवाराहिदेवतां दस्यां वाराहिदेवता प्रीत्यर्थं प्रतिङ्ग्रानुग्रहकटाक्षप्रसादसिद्ध्यर्थं देवी शन्नवरात्रिमहोत्सवाङ्गत्वेन द्वितीयदिवसे अभिषेकार्चनं करिष्ये अस्य यजमानस्य गोत्रोद्भवस्य नामधेयस्य हरदस्य गोत्रोद्भवस्य
रघुरामकृष्णमाचार्यनामधेयस्य धर्मपत्नी विजयलक्ष्मीनामधेय ध्यायामि। ओम हिरण्यवर्णां सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आवाहयामि। ओम तां महावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विद्ये देवीमपक्वजे श्रीर्मा देवी ऋषताम् पादयोः पाद्यं समर्पयामि। ओम कांसोऽस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपक्वजे श्रियं हस्तेषु अर्घ्यं समर्पयामि। ओम चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवदुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये अलक्ष्मीर्वेणस्य तां त्वां वृणे मुखे युद्ध आचमनीयं समर्पयामि। ओम आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तुमायान्तरायाश्च बाह्या अलक्ष्मीः मधुपर्कं समर्पयामि। ओपैतमान् देवदघः कीर्तिश्च मणिनाथः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे। शुद्धोदकस्नानं समर्पयामि। स्नानानन्तरं शुद्ध आचमनीयं समर्पयामि। ओं क्षुत्पिपासामलां ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वान् निर्णुतमे गृहात् वस्त्रयुग्मं समर्पयामि। ओं गन्धद्वारान्दुराधरजा नित्यपुष्टाङ्गरीशिनीं ईश्वरीगुं सर्वभूतानां तामिहोपक्वजे श्रियं स्वर्णयज्ञोपवीतं समर्पयामि। वस्त्र उपवीतधारणानन्तरं शुद्ध आचमनीयं समर्पयामि। श्रीर्मे भजतु अलक्ष्मीर्मे नश्यतु सर्व आभरणानि समर्पयामि। ओम मरदः काममाकूतिं वाचः सत्यमशीमहि पशूनागुं रूपमन्यस्य मयि श्रीश्रयदायजः दिव्यश्रीचन्दनं समर्पयामि। ओं कर्दमेन प्रजाभूतामि सम्भवकर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीं पुष्पाणि समर्पयामि। ओम सिन्धूरारुणविग्रहां तृणयनां माणिक्यमौलिस्फुरत्तारानायकजयखरां स्मितमुखीं आपीनवक्षोरुहां पाणिभ्यां बलिपूर्णरत्नचषकं रक्तोत्पलं बिभ्रतीं सौम्यां रत्नघटस्थरक्तचरणां ध्यायेत् परामम्बिकां करुणां करुणातरङ्गिताक्षीं धृतपाशाङ्कुशपुष्पवानचापाम् अनिमादिभिरावृतां मयूखैः अहमित्येव विभावये भवानीं ध्यायेत् पद्मासनस्थां विकसितवदनां पद्मभद्राजताक्षीं हेमाभां पीतवस्त्रां कराकालितलसद्देवपद्माम्बराङ्गीं सर्वालङ्कारयुक्तां सततमभयदां भक्तनम्रां भवानीं श्रीविद्यां शान्तमूर्तिं सकलसुरनुतां सर्वसम्पत्प्रदात्रीं सकुङ्कुमविलेपनामनकुचुम्बिकस्तूरिकां समन्दहसिते क्षणां सशरजापभाषाङ्कुशाम् अशेषजनमोहिनीमरुणमाल्यभूषोज्ज्वलां जपाकुसुमभासुरां जपविधोस्फरेरम्बिकाम् ओम ऐं ह्रीं श्रीं श्रीमात्रे नमः। श्रीमात्रे नमः अनुकोंड वेस्तुंडि। ओम श्रीमाता श्रीमहाराज्ञी श्रीमत्सिंहासनेश्वरी चिदग्निकुण्डसम्भूता देवकार्यसमुद्यता उद्यद्भानुसहस्रा भानुर्बाहु समन्विता रागस्वरूपपाशाढ्या क्रोधाकाराङ्कुशोज्ज्वला मनोरूपेक्षुकोदण्डा पञ्चजन्मात्रसायकानुदारुणप्रभापूरमज्जद्ब्रह्माण्डमण्डल चम्पकाशोकपुन्नाकसौगन्धिकलसत्कजा कुरुविन्दमनश्रेणीकरत्कोटीरमण्डिता अष्टमीचन्द्रविभ्राटदलिकस्थलजोभिता मुखरन्ध्रकलङ्काभ मृगनाभविशेषकावदनस्परमाङ्गल्यगृहतोरणचल्लिका वक्त्रलक्ष्मीपरीवाह जलन्वीनाभलोचना नवचम्पकपुष्पाभनासा दण्डविराजिता ताराकान्तितिरस्कारे नासाभरणभासुराकदम्बमञ्जरीक्लुप्तकर्णपूरमनोहर
ताटङ्कजुगलीभूतटपरोडुपमण्डल पद्मरागशिरादर्श परिभाविकपोलभूः नव विद्रुमबिम्ब श्रीन्यक्कारि रतनच्छद शुद्ध विद्यांकुराकार द्विजपङ्क्तिद्वयोज्ज्वला कर्पूरवीटिकामोद समाकर्षत्तिकन्तरा निज सल्लापमाधुर्यविनिर्भत्सित गच्छपे मन्दस्मित प्रभापूरमज्जत्कामेशमानस अनाकलित सादृश्य डुबुकश्री विराजिता कामेशबद्धमाङ्गल्य सूत्रजोभित गन्धराकटकाङ्गदकेयूर कमनीय भुजान्विता रत्नग्रेवेश चिन्ताकलोल मुक्ताफलान्विता कामेश्वर प्रेमरत्नमणि प्रतिवनस्तनेनाभ्यालवालरोमाललताफलकुचुध्वजी लक्ष्य रोमलताधारता समुन्नेज मध्यमास्तन भारदलन् मध्यपट्टबन्धवलित्रयारुणारुणकौसुम्भवस्त्रभास्वत्कटीतटी रत्नकिङ्किणिकारम्यरसनादावभूषिता कामेशज्ञानसौभाग्य मार्तवोरुत्वयान्विता माणिक्यमकुडाकार दानुत्वज विराजिता इन्द्रकोप परिक्षिप्त स्मरतूराभजङ्घिका गूढगुल्फा कूर्वपृष्ठरीष्टप्रपदान्विता नख दीधिति सञ्छन्दन मज्जनतमग्न तमोगुण पदत्वय प्रभाजाल पराकृत सरोरुहाजिञ्जानि मणिमण्डीर मण्डित श्रीविरा पदाम्बुज बराली मंदगमना महालावन्यजयपति दर्वारुणानवद्यांगी दर्वाभरणभूषिताजमकामेश्वराङ्गस्थाजिवास्वाधीनवल्लभ सुमेरु मध्यशृङ्गस्था श्रीमन्नकरणाजिकाटिन्तामणिगृहान्तस्था पञ्चब्रह्मादनश्चिरा महापद्माडवेनौस्थ कदम्बवनवासिनी सुधासागर मध्यस्था कामाक्षी कामदाजिनी देवर्षिगणसंहारस्तूयमानात्मवैभवा भण्डासुरवधोद्युक्त शक्तिसेना समन्विता सम्पत्करी समारूढ सिन्धुरव्रज सेविताश्वारूढाधिष्ठिताश्वकोटिकोटिविरावृता चक्र राज रथारूढ़ दंड सर्वाध्वपरिस्पृता केश चक्र रथारूढ़ मंत्रुणी परिसेविता गिरिचक्र रथारूढ़ दंडनाथा पुरस्कृता ज्वालामालिनिका क्षिप्तवह्नि प्राकार मध्यगा भंड सैन्यवधोद्युक्त शक्ति विक्रम हर्षिता नित्यापराक्रमाडोपनिरीक्षण समत्सुगा भंडपुत्र वधोद्युक्त बाला विक्रम निंदिता मंत्रिण्यंबा विरचित विशंग वधतोषिता विशुक्र प्राणहरण वाराहि वीर्यनंदिता मंत्रिण्यंबा विरचित विशुक्र वधतोषिता विशंग प्राणहरण वाराहि वीर्यनंदिता कामेश्वर मुखालोक कल्पित श्री गणेश महागणेश निर्भिन्न विघ्नयंत्र प्रहर्षिता మరిన్ని లేటెస్ట్ అప్డేట్స్ కోసం సబ్స్క్రైబ్ చేయండి.